हर रात 8 बजे। अभिवादये, अहमस्मि नारायण दत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखाः वार्ताः। ऐषमः अर्थसङ्कल्पसत्रं जनवरी मासस्य 31 दिनाङ्कतः आरभेत। वित्तमन्त्रिपदासीना निर्मला सीतारामन् इत्यसौ फेब्रुवरी मासस्य प्रथमे दिनाङ्के प्रस्तुयात् एतदर्थसङ्कल्पपत्रम्। प्रधानमन्त्रिणः नरेन्द्रमोदिनः तृतीयकार्यकालस्य स्यात् प्रथमम् अर्थसङ्कल्पपत्रमेतत्। प्रधानमन्त्री नरेन्द्र मोदी अद्य स्वामित्वयोजनायाः अन्तर्गतं देशस्य 50,000-अधिकग्रामेषु 65 लक्षाधिकानि सम्पत्तिपत्राणि वितरेत्। लाभार्थिभिः सह दृश्यश्रव्यतन्त्रीयं संवादमपि साधयेदसौ। कोलकाता नगरस्य आर्जी कर दुष्कृत्य हत्या प्रकरणे अद्य सियालदह न्यायालयः स्वनिर्णयं श्रावयेत्। संजय रॉय इत्येतस्य मृत्युदण्डादेशः तावत् तत्र अभियाच्यते। महाकुंभ महापर्वणः अद्य षष्ठः दिवसः अस्ति। साम्प्रतं यावत् 7 कोटिभ्यः अपि अधिकाः भक्ताः प्रयागराज संगमे साधितवन्तः पवित्रं स्नानम्। अद्य रक्षामन्त्री राजनाथ सिंहः तावत् प्रयागराजं प्रति गच्छेत्। अथ च इस्रायेलदेशस्य मन्त्रिमण्डलेन सर्वथा स्वीकृतः गाज़ा संघर्षविरामसन्धिः। 33 संख्याकाः बन्धकाः तावत् भवेयुः प्रथमचरणे विमुक्ताः। संघर्षविरामावधिकः सन्धिः स्यात् अनुपालितः श्वः प्रभृति एव। साम्प्रतं वार्ताः विस्तृतीकृताः। जनवरी मासस्य 31 दिनाङ्कतः ऐषमः अर्थसङ्कल्पसत्रं संसदि समारभेत। इतः पूर्वं राष्ट्रपतिपदासीना द्रौपदी मुर्मुः संसदः सदनद्वयीयं संयुक्ताधिवेशनं सम्बोधयेत्। प्रधानमन्त्रिणः नरेन्द्रमोदिनः तृतीयकार्यकालस्य प्रथमम् अर्थसङ्कल्पपत्रम् एतत् स्यात्। यदा वित्तमन्त्रिपदासीना निर्मला सीतारामन्वर्या फेब्रुवरी मासस्य प्रथमे दिनाङ्के एतदर्थसङ्कल्पपत्रं प्रस्तुयात्। प्रधानमन्त्री नरेन्द्र मोदी अद्य दृश्यश्रव्यतन्त्रीय समुपवेशनमाध्यमेन स्वामित्वयोजनान्तर्गतानि सम्पत्तिपत्राणि वितरेत्। कार्यक्रमावधौ 10 राज्याणां 2 केन्द्रशासितप्रदेशयोः 63,200 50,000-अधिकग्रामाणां 65 लक्षाधिकसम्पत्तिस्वामिभ्यः सम्पत्तिपत्राणि प्रदद्यात्। योजना एषा सम्पत्तीनाम् आर्थिकलाभप्राप्तेः सरलप्रवर्धनाय, कोषगतस्य ऋणस्य माध्यमेन संस्थागतं ऋणं सुलभायितुम् अथ सम्पत्तिसम्बद्धविवादानां न्यूनीकरणाय, ग्रामीणक्षेत्रेषु सम्पत्तीनां सम्पदाकरस्य च उचितमूल्याङ्कनसौविध्यसम्पादनाय अथ च व्यापकग्रामस्तरीययोजनानां प्रवर्तनाय सौविध्यातिशयम् उपकल्पयति। प्रधानमन्त्री नरेन्द्र मोदी नवदिल्ल्याम् ऐषमः भारत मोबिलिटी ग्लोबल एक्सपो इत्यस्य वाहनोद्योगपरस्य प्रदर्शनकार्यक्रमस्य शुभारम्भं विहितवान्। प्रधानमन्त्री भारतमण्डपे समायोजितं शुभारम्भसमारोहं ह्यः समबोधयत्। देशस्य सर्वतमः बृहत्तमम् एतत् मोबिलिटी एक्सपो इत्येतत् प्रदर्शनं भारतमण्डपम् इत्यत्र, दिल्ल्याः यशोभूमिः इत्यत्र, ग्रेटर नोएडा स्थितस्य इंडिया एक्सपो सेंटर एंड मार्ट इत्यत्र युगपदेव समायोज्यते इति अवधेयम्। प्रधानमन्त्री मोदी अत्र न्यरूपयत् यत् देशे मध्यमवर्गस्य प्रवर्धितेन सहभागेन, नगरीकरणेन च सहैव निर्माणमधिभारतम् इत्येतस्याः नीतेः साहाय्येन अपि वाहनोद्योगः प्रवर्धमानः इति। भारत की सबसे बड़ी युवा आबादी, मिडिल क्लास का लगातार बढ़ता दायरा, तेजी से होता अर्बनाइजेशन, भारत में बन रहा आधुनिक इंफ्रास्ट्रक्चर, मेक इन इंडिया से अफोर्डेबल व्हीकल, ये सारे फैक्टर्स भारत में ऑटो सेक्टर की ग्रोथ को पुश करने वाले हैं, नई ताकत देने वाले हैं।
प्रधानमन्त्रिणः नरेन्द्रमोदिनः अध्यक्षतायां सम्पन्ने केन्द्रीयमन्त्रिमण्डलीयोपवेशने महत्त्वपूर्णः निर्णयः अचिरात् स्वीकृतिं गतः। केन्द्रीयसूचनाप्रसारणमन्त्री अश्विनी वैष्णवः समसूचयत् यत् प्रधानमन्त्रिणा मोदिना श्रीहरिकोटा प्रक्षेप्यास्त्रकेन्द्रे प्रायः 400 कोटिरूप्यकैः विनिर्मीयमाणः तृतीयप्रक्षेप्यास्त्रसंरचनापरः मञ्चः अनुमोदितः। एतेन हि भारतम् अन्तरिक्षक्षेत्रे इतोपि द्रुततरां गतिं विकासदृष्ट्या अवाप्नुयात्। सहैव केन्द्रीयमन्त्रिणा एतदपि संसूचितं यत् प्रधानमन्त्री केन्द्रप्रशासनस्य कर्मचारिभ्यः 8मः वेतनायोगः अपि अनुशंसितः। 8मवेतनायोगस्य अध्यक्षं समेत्य सदस्यद्वयस्य नियुक्तिः यथाशीघ्रमेव भविष्यति इति अवधेयास्पदम्। केन्द्रप्रशासनेन ऐषमः अर्थसङ्कल्पपत्रप्रस्तुतेः प्राक् केन्द्रीयकर्मचारिभ्यः सुखावहं वृत्तं प्रदत्तमस्ति। प्रधानमन्त्री नरेन्द्रमोदी 8मस्य वेतनायोगस्य सङ्घटनम् अनुमतवान्। एतदनुमोदनम् अभिलक्ष्य रेलविभागीयाः पदाधिकारिणः केन्द्रीयमन्त्रिणम् अश्विनी वैष्णवं सम्मिल्य प्रधानमन्त्रिणं मोदिनं प्रति स्वकार्तज्ञं प्रकटितवन्तः। निखिलदेशस्य सर्वकारीयकर्मचारिसङ्घटनैः अपि 8मवेतनायोगस्य अभ्युपगमनाय प्रधानमन्त्री नरेन्द्रमोदी धन्यवादैः भाजितः अस्ति। ह्यः राष्ट्रपतिभवने समायोजिते समारोहे राष्ट्रपतिना गतवर्षमुपलक्ष्य राष्ट्रियखेलपुरस्काराः प्रदत्ताः। ऐषमः 4 क्रीडकाः देशस्य सर्वोच्चखेलसम्मानेन मेजर ध्यानचन्द खेलरत्नपुरस्कारेण सभाजिताः। राष्ट्रपतिः द्रौपदी मुर्मुवर्या प्रप्रथमं शत्रुञ्जय क्रीडकं डोम्मा राजू गुकेशं मेजर ध्यानचन्द खेलरत्नपुरस्कारेण समामानयत्। एतदतिरिच्य ओलिम्पिक् इति विश्वस्पर्धायां पदकद्वयविजेत्री लक्ष्यवेधक्रीडिका मनुभाकरः, हॉकीदलनायकः हरमनप्रीतसिंहः, विशिष्टक्रीडकः प्रवीणकुमारः च मेजर ध्यानचन्द खेलरत्नपुरस्कारेण सममानिताः। पेरिस् पैरालम्पिक्स् इति विशिष्टविश्वस्पर्धायां कुन्तक्षेपस्पर्धायां स्वर्णपदकविजेतारं नवदीपं समेत्य 34 क्रीडकाः तावत् अर्जुनसम्मानेन पुरस्कृताः। एतदतिरिच्य 5 प्रशिक्षकाः द्रोणाचार्यपुरस्कारेण अपि सम्मानिताः। भारतीय जनता पार्टी इति दलेन ह्यः दिल्ल्यां स्वीयं प्रथमं सङ्कल्पपत्रमस्ति प्रकाशितं। सर्वेभ्यः वर्गेभ्यः प्रतिवचनमञ्जूषा तावत् एतेन दलेन समुद्घाटिता। भाजपा इति दलस्य राष्ट्रीयाध्यक्षः जगत्प्रकाश नड्डाः सङ्कल्पपत्रं प्रकाशयन् महिलाभ्यः प्रतिमासं 2,500 रूप्यकाणि प्रदातुं, वृद्धेभ्यश्च 300 रूप्यकाणां सेवानिवृत्तिपरं प्रतिवचनं च पूरयितुं समुदघोषयत्। भाजपादलेन आयुष्मानयोजना इत्येतस्याः अन्तर्गतं 5 लाख रूप्यकाणाम् आगोपयोजनाम् अतिरिच्य विरच्यमान दिल्ली प्रशासनद्वारा अतिरिक्त 5 लाख रूप्यकाणाम् आगोपार्थमपि समुद्घुष्टम्। महानसे उपयुज्यमाने वातीन्धने अपि 500 रूप्यकाणाम् अतिरिक्त सहायतार्थम् अथ होलिका-दीपावली-पर्वणोः इतोपि वातीन्धनदानाय प्रतिवचनम् अत्र सङ्कल्पपत्रे अनुज्ञातमस्ति। केन्द्रीय सूचना प्रसारण सचिवः संजय जाजू इत्यसौ महाराष्ट्रस्य छत्रपति संभाजीनगरे अजन्ता एलोरा इत्यत्र अन्ताराष्ट्रीय चलच्चित्रमहोत्सवम् उद्दिश्य यात्रां समपादयत्। भारतस्य सांस्कृतिकीं परम्परां प्रशंसन् असौ अवदत् यत् अस्माकं देशे कला नृत्यनाटकैः सह अतीव प्राचीनसम्बन्धः अस्ति इति। असौ प्रधानमन्त्रिणः नरेन्द्रमोदिनः भारतीयचलच्चित्रं भारतस्य प्रभावकं शक्तिसङ्कुलम् इति वचनमपि उदलेखयत्। उक्तं च तेन यत् भारतीयं चलच्चित्रम् अस्मदीया प्रभाविनी शक्तिः इति। शक्त्या हि एतया अस्मदीया कला संस्कृतिः च निखिले अपि जगति अनुभूयते अथ च चलच्चित्रोद्योगेन अस्माकं रचनात्मकार्थव्यवस्था अपि वरीवृध्यते। महापर्व महाकुम्भमालक्ष्य कोटिशः श्रद्धालवः प्रयागराजमागम्यमानाः। यतः महाकुम्भः आयोजनमात्रमेव न प्रत्युत मानवेभ्यः शाश्वतभक्तेः अपि प्रमाणत्वेन आध्यात्मिकैकतायाः विशेषोत्सवः अस्ति। तावत् महाकुम्भसमायोजनं सुचारुतया सुरक्षितरीत्या च सम्पन्नं भूयात् तदर्थम् उत्तरप्रदेशप्रशासनेन युद्धस्तरसदृशम् आरक्षिव्यवस्थापनं सर्वत्र विहितमस्ति।
देशस्य अनेकेषु राज्येषु शैत्यप्रकोपः सन्ततम् अनुभूयमानः। उत्तराखण्डे हिमाचलप्रदेशे अपि पश्चिमवर्ति विक्षोभप्रभावात् ऋतुगतं परिवर्तनं दृश्यमानं। जनवरी मासस्य 29 दिनाङ्कं यावत् तत्र वृष्टेः हिमपातस्य च प्रबला सम्भावना अपि प्रकाशितपूर्वा एव। राजस्थाने अपि शैत्याधिक्यम् अङ्क्यमानमस्ति। तावत् दिल्ल्यां पुनरपि वातावरणे परिवर्तनं लक्ष्यमाणमस्ति। दिल्लीं राष्ट्रियराजधानीक्षेत्रं समेत्य उत्तरवर्त्यादिभारतं यथादिनारम्भं निहाराच्छन्नं दरीदृश्यते। एतस्मात् कारणात् दृश्यतायाः न्यूनतायां सत्यां यातायातव्यवस्था अपि बहुधा कुप्रभाविता दृष्टिं गता। रेलयान विमानादीनाम् अपि परिचालनं विलम्बायमानं जायते। दक्षिणाफ्रिकादेशे सुवर्णस्य अवैधखननकेन्द्रे सङ्कटापन्नाः 200-अधिकजनाः साहाय्योद्धाराभियानात् पश्चात् सुरक्षिताः जाताः सन्ति। जोहान्सबर्ग इत्यतः प्रायः 150 किलोमीटर मिते दूरे दक्षिणपश्चिमदिशि स्थिते एतस्मिन् खननकेन्द्रे 2 मासाभ्यां 400 खननकर्मिणः निबद्धाः आसन्। परं साहाय्योद्धारकर्मिभिः 200 जनानां मोचनम् अतिरिच्य प्रायः 80 कर्मिणां शवाः अपि ततः निष्कासिताः। वस्तुतः गतवर्षस्य नवम्बर मासे दक्षिणाफ्रिकादेशे आरक्षिभिः अवैधखननं विरुध्य देशव्यापी अभियानम् आरब्धमासीत्, यस्य अनन्तरम् अवैधखननकर्म कुर्वद्भिः एतैः भूगतं शरणं स्वीकृतमासीत्। वार्तासंस्करणमेतत् तावत् एतेनैव अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।